व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः सर्वे छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने प्रत्ययस्य लुक्श्लुलुपः इति सूत्रस्य व्याख्यानं सम्पूर्णं जातम्। अद्य प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रस्य व्याख्यानं क्रियते। प्रत्ययस्य लोपः इति प्रत्ययलोपः तस्मिन् प्रत्ययलोपे लक्ष्यते अनेन तद्लक्षणं। तत्र लक्षणशब्दः करणे लुट् प्रत्ययान्तः प्रत्ययः लक्षणं निमित्तं यस्य तत् प्रत्ययलक्षणम् इति प्रत्ययलक्षणम् इत्यस्य अत्र बहुव्रीहि समासः। प्रत्ययस्य लोपे सति प्रत्यय निमित्तकं कार्यं स्यात् इत्यर्थः एतत् सम्पद्यते। अतएव वृत्तौ अपि लिखितं वर्तते प्रत्ययलुप्तेऽपि तदाश्रितं कार्यं स्यात् इत्यर्थः। एवं रूपेण एतस्य सूत्रस्य अर्थः सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां प्रतिपादितं वर्तते। महाभाष्ये तावत् एकस्य पदस्य तत्र प्रयोजनम् अत्र उच्यते। तत्र प्रथमं वर्तते प्रत्ययग्रहणं किमर्थम्। प्रथम प्रत्ययग्रहणं प्रत्ययलोपे इति प्रत्ययग्रहणं वर्तते, तस्य विषये चिन्तनं वर्तते। तो प्रत्ययग्रहणं किमर्थम् इति प्रश्नः कथम् उत्थापितः। पूर्वम् एतस्मिन् विषये विचारः करणीयः। यतोहि यदा तादृशः विचारः भवति तर्हि स्वयमेव तत्र ज्ञानं भवितुं शक्नुयात्। वस्तुतः प्रत्ययनिमित्तं यत् कार्यं तत्र लोपे भवति एवं रूपेण यदा उच्यते तर्हि प्रत्ययनिमित्तं कार्यं भवति प्रत्ययनिमित्तं कार्यं लोपे भवति इति स्यात् यदा प्रत्ययग्रहणं न क्रियते। तो तर्हि कस्य लोपे प्रत्ययनिमित्तं कार्यं भवति इति जिज्ञासायाम् उपस्थितत्वात् प्रत्ययस्यैव ग्रहणं स्वतः स्यात्। तेन प्रत्ययलोपे प्रत्ययनिमित्तकं कार्यं स्यात् इति अर्थः स्वयमेव भवेत्। फलतः प्रत्ययग्रहणस्य आवश्यकता नास्ति इति प्रश्नः। एतस्य समाधानं वदति भाष्यकारः। लोपे प्रत्ययलक्षणम् इत्युच्यमाने सौरथी वहति गुरूपोत्तम लक्षणः स्यं प्रसज्येत। का कथा वर्तते सौरथी वह्यति इत्यत्र तावत् उच्यते। अत्र सुपूर्वक रम धातोः यदा थन प्रत्ययः क्रियते तदा सुरथ इति शब्दः भवति। औणादिकः अत्र थन प्रत्ययः। एवं हन धातोः यदा क्ता प्रत्ययः क्रियते अनुदात्तोपदेश इत्यादि सूत्रेण अत्र हन घटकस्य नकारस्य लोपे कृते सति हत इति भवति। तत्र वि इत्युपसर्ग स्यात् विहत इति भवति। तो अत्र सुरथ विहित शब्द यदा सुरथस्य अपत्यम या सुरथस्य गोत्रापत्यम इत्यादि
विग्रहे अत्र सुरथ शब्दः हत शब्दः यतो हि अकारान्तः अतः अत इय इति सूत्रेण अत्र इय प्रत्ययः भवति। तेन सौरथी अथ च वैहतिः इति भवति। अनन्तरम् अत्र किं स्यात्? यतो हि अत्र यदा इय प्रत्ययः भवति तदा सुरथ इत्यत्र मकारस्य नकारस्य च तत्र ग्रहणात् अत्र सूत्रमेकं वर्तते अपत्याधिकारे। अत्र अणियोरनार्षयो गुरुपोत्तमयोः शं गोत्रे। तो अत्र यह न तत्र रम इत्यत्र सुरथ इत्यत्र रम इत्यत्र यह रकारस्य लोपः एवं हन इत्यत्र यत्र सुरथ इत्यत्र मकारस्य लोपः तो रम धातु वर्तते। एवमेव अत्र हन इत्यत्र डकारस्य लोपः। तो तयोः लोपयोः अत्र प्रत्ययलक्षणेन आदाय अत्र सुरथ शब्दः विहत शब्दः तत्र उपोत्तम गुरुः भवति। उपोत्तम गुरुः सत्वात् अणियोर्नार्षयोर् गुरुपोत्तमयोः शं गोत्रे इति सूत्रेण अत्र शं स्यात्। अत्र शं स्यात्। तो शङः अत्र प्राप्तिः स्यात्। तत्र तस्य लोपेऽपि स्यात्। यदा अत्र प्रत्ययग्रहणे न क्रियते प्रत्ययग्रहणे क्रियते तो प्रत्ययग्रहणे सति तत्र विरुद्धत्वात् अयम् अर्थः न भवति। प्रत्ययलोपे तस्य पुनः प्रादुर्भावः इति स्वरूपं तस्य भवति। तर्हि लोप विधानम् अनर्थकं स्यात्। तस्मात् प्रत्ययनिमित्तकं निमित्तं कार्यं प्रत्ययलोपे भवति इति सूत्रस्य अर्थः स्वीक्रियते। तो एवं रूपः अत्र विचारः भवति। अत्रापि सौरथ सौरथी वैहति इत्यत्र इय प्रत्यन्तस्यापि अत्र यदा ङि प्रत्ययः क्रियते तदा इकारस्य लोपे सति सौरथी वैहति इति रूपं जायते। एवं प्रत्यय शब्दस्य अग्रहणे अत्र सौरथी वैहति इत्यत्र दोषः एवं भूतः समापतति। भाष्यकारः अत्र विचारयति अत्र सौरथी वैहति इत्यत्र यः दोषः भवद्भिः दत्तः स दोषः न समीचीनः। कारणं किमस्ति? तत्र लोपे प्रत्ययलक्षणम् इत्युच्यमानेऽपि तत्र एतस्य अर्थः कः स्यात्? तस्य अर्थः भवता चेत् लोपः लोपे प्रत्ययलक्षणं भवति अर्थात् प्रत्ययस्य प्रादुर्भावः भवति इत्युच्यते। तर्हि कथम् अयम् अर्थः स्यात् इति प्रश्नः भवति। कथं तर्हि प्रत्ययलक्षणं यस्य कार्यस्तत् लुप्तेऽपि भवति इति एवम् अर्थः कथम् आगच्छेत्? तत्रोच्यते इदं तर्हि प्रयोजनं सति प्रत्यये यत् प्राप्नोति तत् प्रत्ययलक्षणेन यथा स्यात् लोपोत्तर कालं यत् प्राप्नोति तत् प्रत्ययलक्षणेन मा भूत् इत्यर्थः। तात्पर्यमस्ति कि प्रत्ययस्य सन्निधाने तन्निमित्तमादाय यत् कार्यं प्राप्नोति तत् प्रत्ययस्य लुक्यस्यप्यपि तत् कार्यं भवति प्रत्ययलक्षणेन। किन्तु लोपोत्तरं यत् प्राप्नोति तत् प्रत्ययलक्षणेन न भवेत् एवम् अर्थम् अयं विचारः प्रयुज्यते। लोपोत्तर कालं यत् प्राप्नोति तत् प्रत्ययलक्षणेन मा भूत् एतदर्थम् अत्र अयम् अर्थः क्रियते। प्रश्नः भवति एतस्य एवं भूतस्य अर्थस्य किं प्रयोजनम् आगच्छति? किं प्रयोजनं? तदा उच्यते ग्रामणीकुलं सेनानीकुलं। ग्रामं नयति इति ग्रामणी, सेनां नयति इति सेनानी। अतः क्युप् प्रत्यये कृते सति ग्रामणी सेना तो ग्रामीण तत्र ग्रामीण्याः कुलं ग्रामिणी ग्रामणीकुलं
सेनानिन्यः कुलं सेनानिकुलम् अत्र उत्तरपदे ह्रस्वः भवति। ह्रस्वे सति अत्र क्युप् प्रत्ययं प्रत्यलोप प्रत्यलक्षण आदाय ह्रस्वस्य पिति कृत् तुक् इति तुक् प्राप्नोति। स न भवेत् स मा भूत् इति लिखित्युक्ते तत्कार्यं न भवेत् एतदर्थम् एतत् स्वीकृते यतो हि क्युप् प्रत्ययस्य लोपः कुप् प्रत्ययम् अतिकृत्य अतयद् ह्रस्वस्य पिति कृत् तुक् यत् प्राप्नोति तन्न भवति। एवम् अर्थम् अत्र अयम् अर्थः एतत् सूत्रस्य करणीयः भवति यत् सति प्रत्यय यत् प्राप्नोति तत् प्रत्ययलक्षणं यथा स्यात् लोपोत्तर कालं यत् प्राप्नोति तत् लक्षणं तेन अत्र दोषः न भवति सेनानिकुलं ग्रामीणकुलम् इत्यत्र। अत्र भाष्यकारः एतस्यापि निराकरणं विदधाति। स कथयति यदि तर्हि यत् सति प्रत्यय प्राप्नोति तत् प्रत्ययलक्षणेन भवति लोपोत्तर कालं यत् प्राप्नोति तन्न भवति इत्युच्यते तन्न समीचीनम्। कथं तत्र जगत् जनगत् इत्यत्र तुक् न प्राप्नोति। अत्र गच्छति इति जगत् जनति इति जनगत् अत्र गम धातु वर्तते तस्मात् अत्र गम धातोः अत्र तत्र द्युति गम जुहुत्यादीनां द्वे च गमेः क्युप् इति सूत्रं वर्तते। तो अनेन क्युप् भवति गमादिना गमेः तत्र द्वित्वं भवति तेन गम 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 जगम जगम क्युप् इति भवति। अत्र मकारस्य तत्र लोपः भवति अनन्तरं ह्रस्वस्य पित्कुतुकेन तुकि कृते सति जगत् इति सिद्ध्यति। एवमेव तत्र जनगत् इत्यत्रापि तथैव वर्तते। अत्र नुक् इत्यस्य आगमः भवति तत्र गम गम जगम अत्र नुक् इति आगमे सति जनगत् जनग इति भवति ह्रस्वस्य पित्कुतुके कृते जनगत् इति भवति। अत्र तुक् यतो हि अत्र तुक् यत् प्राप्नोति तत् क्युप् प्रत्ययम् आदाय क्युपः तु सर्वापहार लोपः भवति तर्हि अत्र तुकः विधानं न प्राप्नोति यतो हि भवान् कथयति लोपोत्तर काले यत् प्राप्नोति तन्न भवति। तो अत्र तुक् प्राप्तिः न स्यात् लोपोत्तर कालं ही अत्र तुगागमः यतो लोपस्य अनन्तरमेव तुगागमः भवति। तस्मात् नार्थः एवं अर्थेन प्रत्यग्रहणेन अतः अत्र एतदर्थम् अत्र प्रत्यग्रहणस्य आवश्यकता न भवति। तत्र प्रश्नः भवति तर्हि अत्र ग्रामीणकुलं सेनानिकुलम् एतस्य किं स्यात् अत्र कथं तुकः वारणं भवेत् चेत् एवं भूतः अर्थः न क्रियते तर्हि सेनानिकुलं ग्रामीणकुलम् इत्यत्र दोषः स्यादेव। तत्रोच्यते बहिरंगम ह्रस्वत्वम् अंतरंगस्तुक् सेनानिकुलं ग्रामीणकुलम् अत्र ग्रामीणी इत्यत्र यः ह्रस्वः भवति सेनानी इत्यत्र यः ह्रस्वः भवति सः ह्रस्वः बहिरंगः तुक् अंतरंगः। तो यदा अत्र ह्रस्वस्य तुक् इति सूत्रम् तुक् विधानाय आगच्छति तर्हि यः ह्रस्वः बहिरंगः वर्तते सः असिद्धः भवति। असिद्धं बहिरंगम अंतरंगे अंतरंगे कार्य कर्तव्ये बहिरंगम असिद्धं भवति। तो तस्य असिद्धत्वात् ग्रामीणीकुलं सेनानीकुलम् इति दीर्घः तत्र दृश्यते। तो दीर्घस्य सत्त्वात् तत्र ह्रस्वस्य प्रकृतुक् इति सूत्रेण अत्र तुकः प्राप्तिरेव न भवति इति कृत्वा अत्र न दोषः। फलतः अत्र तादृशः प्रयोगः करणीयः एव। तत्रोचते इदं तर्हि प्रयोजनं कृष्ण प्रत्यय लोपे प्रत्यय लक्षणं यथा स्यात् एकदेश लोपे मा भूत्। अर्थात यत्र प्रत्ययस्य संपूर्णं यत् स्वरूपं वर्तते तस्य यदा लोपः भवति तदा प्रत्यय निमित्तकं यत् कार्यं तद् भवति चेत् प्रत्ययस्य कस्यचित् एक भागस्य लोपः यत्र वर्तते तत्र न भवति। यथा आग्नीत संरायस्पोषेणग्निशील
अत्र किं वर्तते? अत्र आंग पूर्वक हन धातु, तस्मात् अत्र लुङ्लकारः अत्र आत्मनेपदं भवति आंगोऽयं हनः इति सूत्रेण। तो आ हन लुङ् भवति, लकारस्य स्थाने अत्र प्रथम पुरुषैकवचने इति त प्रत्ययः, तर्हि आहन त इति भवति। अत्र च्रि भवति, सिच् भवति, अत्र वृद्धि भवति, अथ च तत्र नहीं वृद्धि नहीं, तत्र गमहनस्य लोपः किंतनि सूत्रेण उपधायाः लोपः भवति। अथ च अत्र कुत्वं जायते, तो कुत्वे सति अत्र घन इति भवति, तो आ घन त इति जायते। अत्र च्रि सिच् भवति, अत्र सिच् इत्यस्य सत्वात् अत्र तत्र एवं तत्र आग्नित्यत्र आत्मनेपदे तत्र एकवचनं वर्तते, तत्र इट् भवति, अथ च तत्र ईडागमो भवति, तेन इट् इति सूत्रेण अत्र सिचः लोपे सति आघ्नीत इति रूपं सिद्ध्यति। तो अत्र सिचः लोपः वर्तते, संपूर्णस्य प्रत्ययस्य लोपः नास्ति, केवलं प्रत्ययस्य एकभागस्य लोपः वर्तते कृत्वा अत्र दोषः भवेत्। एवमेव ग्मीय इति अत्र गमधातुः, अत्रापि समोगम इति सम्पूर्वगम धातुः सत्वात् अत्रापि बिल्लिङ् लकारस्य एतत् रूपं वर्तते। अत्रापि सम्पूर्वगम धातुः समगम, ला अत्रापि तत्र त प्रत्ययः, लिंगः स्यूट् इत्यनेन स्यूट् आगमः भवति, तेन सम गम ईय तत्र नहीं एवं तत्र उत्तम पुरुष एकवचने रूपं वर्तते, इट् इत्यस्थाने तत्र अ इति आदेशः भवति, तेन संगम ईय अ इत्यवस्थायाम् अत्रापि तत्र गमहन इत्यादि सूत्रेण अत्र उपधायाः लोपे सति गम इति भवति, गम ईय, तो संगम ईय वर्णसमये संगमीय इति रूपं जायते। अत्रापि एकदेशस्य लोपः, यतोहि सीयुट् इति वर्तते, अत्र उट् इत्यस्य लोपः वर्तते। एवं एकदेशस्य यत्र लोपः वर्तते तम आदाय तत्कार्यो न भवति इति भाष्यकारस्य वचनं वर्तते। अत्र भाष्यकारः कथयति यतोहि प्रत्ययस्य लुक् लुपः इति सूत्र व्याख्यानेपि उत्तरार्थं च द्वितीयं कर्तव्यं कृष्ण प्रत्यय लोपे प्रत्यय लक्षणं यथा स्यात् एक दूसरे माभूत आग्नीत समरायस्पोषेण अग्मीय एवं रूपेण अत्र अयं प्रयोगः तत्रापि दत्तः वर्तते। एतौ प्रयोगौ दत्तौ वर्तेते। तर्हि भाष्यकारः कथयति यत् प्रत्ययस्य लुक् सुलूपः इत्यत्र प्रत्ययग्रहणस्य प्रयोजन विषये आग्नीत सम्रायस्पोक्षेण गमीय इति उदाहरणद्वयं तत्र दत्तं वर्तते। एतस्य सूत्रस्यापि एतत् उदाहरणद्वयम् अत्र दत्तं वर्तते। तो यदा तेनैव प्रत्ययलक्षणेन तत्र कार्यं स्यात् तो अत्र कथं करणीयं भवेत्? अतः भाष्यकारः कहति पूर्वस्मिन् योगे प्रत्ययग्रहणस्य एतत् प्रयोजनम् उक्तम् अन्यतरत् शक्यम् अकर्तुम्, अर्थात एकत्र प्रत्ययग्रहणस्य ग्रहणं न करणीयम्। तो अनेन तत्र ज्ञातं भवति यत् प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रे यत् प्रत्ययलोपे इत्यत्र प्रत्ययग्रहणं वर्तते तन्न करणीयम्, अन्यतर इत्यनेन ज्ञायते। यतोहि अत्रैव एतस्य विषये विचारः सञ्जातः, तत्र तु नैव सञ्जातः। भाष्यकारः इत्थं तत्र नोक्तवान्, अत्र च उक्तवान्। अतः अत्र एकमेव प्रत्ययग्रहणं करणीयम्, उभयत्र प्रत्ययग्रहणं न करणीयम्। अतएव कैयटः अपि कथयति एकमेव प्रत्ययग्रहणं सामर्थ्यात् कृत्स्न
प्रत्यय लोप प्रतिपादने समर्थम, अर्थात अत्र प्रत्ययग्रहणं करोतु वा तत्र वा प्रत्ययग्रहणं करोतु। तो प्रत्ययस्य लुक् श्लु लुपः इत्यत्र तत्र करणे प्रयोजनं वर्तते, अतः तत्र प्रत्ययलक्षणं भवतु। प्रत्ययलोपे प्रत्ययलक्षणम्, अत्र लोपे लोपे प्रत्ययलक्षणम् इत्यनेन प्रत्ययः स्वयमेव तत्र ज्ञानं भवितुमर्हति इति कृत्वा अत्र प्रत्ययग्रहणस्य आवश्यकता नास्ति। अनया रीत्या अत्र प्रत्ययग्रहणस्य प्रत्याख्यानं भवति इति भाष्यकारस्य आशयः। अतएव अन्यत्र शक्यम अकर्तुम्, किंतु पुनरपि कृतं वर्तते भगवता पाणिनिना। तर्हि किं करणीयम् एतस्मिन् विषये? तत्र अत्र प्रत्ययग्रहणस्य यद्यपि तादृशं प्रयोजनं नैव सिद्ध्यति भाष्यदृशा, तथापि कथंचित् स्पष्टप्रतिपत्तये तस्य कथंचित् ग्रहणं कर्तुं शक्यते। किन्तु वस्तुतः अत्र प्रत्ययग्रहणस्य प्रत्याख्यानम् अनया रीत्या भगवता भाष्यकारेण अत्र कृतम्। एतस्य विषये प्रत्याख्यान विषये किंचित तत्र अपरं प्रयोजनं तर्को वा नैव दृश्यते। अतएव उद्योतकारः अपि व्यवस्थापयति, एवंच अनयोः फलान्तराभिनिवेशो भाष्य विरुद्धः, अर्थात् उभयत्र करणस्य तत्र आवश्यकता नास्ति, यतोहि तत्र एकम् एव फलम् उभयोः वर्तते। अतएव भाष्यकारः केवलं तत् उदाहरणद्वयं तत्र अत्रापि प्रयुक्तं तत्रापि प्रयुक्तं, तेन एकेनैव प्रयोगद्वयस्य सिद्धत्वात् उभयत्र प्रत्ययग्रहणस्य प्रयोजनत्वेन तद्दानं समीचीनं नास्ति इत्यर्थः। अनेन एकं प्रत्ययग्रहणम् अत्र प्रत्याख्यायते, तेन एतस्य प्रत्ययस्य ग्रहणस्य प्रत्याख्यानं स्वीकरणीयं, किन्तु स्पष्टप्रतिपत्तये शीघ्रतया परिज्ञानाय, यतोहि सर्वेपि एवं रीत्या तादृशस्य प्रत्ययग्रहणस्य विषये विचारं कर्तुं समर्थाः न भवन्ति। ये अतीव विज्ञाः ते एव तथा कर्तुं शक्नुवन्ति इति कृत्वा अत्र प्रत्ययग्रहणं कथं तत्र कर्तुं शक्यते, एवं विचारः। अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इत्यत्र द्वितीयं प्रत्ययलक्षणविषये तत्र चिन्तनमस्ति। किमर्थं तत्र प्रत्ययलक्षणम् इत्यत्र प्रत्ययग्रहणस्य आवश्यकता वर्तते? प्रत्ययलोपे लक्षणम् इत्येव सूत्रमस्तु। लक्षणम् इति कृत्वा तत्र प्रत्यासत्या तस्य ज्ञानं स्वयमेव स्यात्, अतः अत्र प्रत्ययग्रहणस्य आवश्यकता नास्ति इति प्रश्नस्य आशयः। भाष्यकारः एतस्य समाधानं अतीव शोभनया रीत्या ददति। प्रत्ययलक्षणं यथा स्यात् वर्णलक्षणं मा भूत् इति। तात्पर्यम् इत्थं वर्तते, तत्र प्रत्ययनिमित्तं यत् प्रत्ययसम्बन्धि कार्यं तद्भवेत्, किन्तु प्रत्ययं निमित्तीकृत्य वर्ण विषयं यत् कार्यं तन्न भवेत्। यथा प्रयोजनं तत्र दत्तं वर्तते, गवे हितं गोहितं रायः कुलं रैकुलम्। अत्र प्रत्ययलोपे प्रत्ययलक्षणेन तत्र ङे विभक्तिम् आदाय ङे विभक्तिम् आदाय गवे इत्यत्र, ङस्य विभक्तिम् आदाय रायः कुलम् इत्यत्र अवादेशः गवे हितम् इत्यत्र रायः कुलम् इत्यत्र आय आदेशः भवतु भविष्यति। भवतु नाम किं भविष्यति चेत् प्रत्ययलक्षणम् इत्यत्र प्रत्ययग्रहणं न क्रियते, यतोहि अत्रापि प्रत्ययनिमित्तकं कार्यं वर्तते। किञ्च कार्यं तद् वर्तते, तत्र गो इत्यत्र गो घटकस्य ओकारस्य अवादेशः,
रयि घटकस्य ऐकारस्य आयादेशः। एतत् कार्यं तत्र प्रत्ययलक्षणं कार्यं नास्ति, परन्तु अच् निमित्तकं कार्यं वर्तते। यतोहि तत्र एचः अचि परे अयादयः प्रत्ययः अयादयः आदेशः भवन्ति, तदर्थं तद् वक्तुं शक्यते। अतः अत्र विचार्यते। भाष्यकारः अत्र वर्णलक्षणं न भवत् एव रूपेण तत्र प्रत्ययग्रहणस्य प्रयोजनम् अत्र समाहितवान्। अनेन तत्र ज्ञायते यत् एतस्य प्रत्ययलक्षणं घटकस्य प्रत्ययस्य तत्र आवश्यकता वर्तत एव। अधुना एतस्य सूत्रस्य आवश्यकता विषये विचारः भवति। किमर्थं पुनरिदमुच्यते, अर्थात प्रत्ययलोपे प्रत्ययलक्षण सूत्रस्यैव का आवश्यकता वर्तते इति प्रश्नः। कथम् अयं प्रश्नः वर्तते? यतोहि तत्र स्थानिवदादेशो नलविधौ इति सूत्रं तत्र अलनिष्ठ धर्म भिन्न धर्माति देश विषये तज्जागर्ति। एवं यत्र अलमात्र धर्मः यः वर्तते तस्य विषये तत्र अचः परस्मिन् पूर्वविधौ इति सूत्रं जागर्ति। तो यत्र स्थानिविदादेशो नलविधौ इति सूत्रेण स्थानिद्भावः भवितुमर्हति तत्र तेन स्यात्। यत्र च अचः परस्मिन् पूर्वविधौ इति सूत्रेण तत्स्थानिभावः भवितुमर्हति तेन स्यात्। तो तत्र यत्र यत्र तस्य प्रत्ययस्य लोपः तत्र स्थानिवद्भावमादाय तन्निमित्तकस्य कार्यस्य सिद्धे सति एतत्सूत्रं व्यर्थम्, एतत्सूत्रस्य आवश्यकता नास्ति इति कृत्वा किमर्थं पुनरुदमुच्यते इति प्रश्नः। भाष्यकारः एतस्य विषये तत्र समाधानं वदति। प्रत्ययलोपे प्रत्ययलक्षणवचनं तत्र किं प्रयोजनम् एतस्य वर्तते? प्रत्ययलोपे प्रत्ययलक्षणम् इत्युच्यते सदन्वाख्यानात् शास्त्रस्य। प्रत्ययलोपे प्रत्ययलक्षणं यत् सूत्रम् उच्यते किमर्थं? शास्त्रस्य सदन्वाख्यानात्। शास्त्रं यत् वर्तते तत्र सत् अन्वाख्यानं विदधाति। सत् शास्त्रेण अन्वाख्यायते, अर्थात तत्र सतो वा शास्त्रम् अन्वाख्यायकं भवति। तो यत् सत् वर्तते शास्त्रं तदेव शास्त्रम् अन्वाख्यापकं भवति, यत् असत् वर्तते तत् अन्वाख्यापकं न भवति। चेत् अत्र इदं सूत्रं न स्यात् तर्हि तत्र प्रत्ययनिमित्तकं यत् कार्यं भवति तन्न भवितुमर्हति। अतएव एतस्य शास्त्रस्य तत्र आवश्यकता वर्तते। सदन्वाख्यानात् शास्त्रस्य यथा उग्दिचां श्रवणस्थाने च उग्दिचां श्रवणस्थाने धातुः इति सूत्रं वर्तते। तो यत्र प्रत्ययः वर्तते तदैव एतत् सूत्रस्य प्रवृत्तिः स्यात्। यथा अत्र गोमत शब्दात् यवमत शब्दात् अत्र औ प्रत्यय कृते सति श्रवणस्थाने औ इति परे उग्दिचां श्रवणस्थाने च धातोः उग्दिचां श्रवणस्थाने धातोः इति सूत्रेण अत्र नुमागमः स्यात्। तेन गोमन्तौ यवमन्तौ इति एवं भूतानां प्रयोगाणां सिद्धिः स्यात्। किन्तु गोवान् यववान् इत्यत्र यतोहि अत्र हर्याभ्यो दीर्घास्तुतिः वृत्तं हर् इति सूत्रेण सुप्रत्ययस्य लोपः सञ्जातः। अत्र प्रत्ययं नास्ति, तो तस्य प्रत्ययस्य अविद्यमानत्वात् अत्र नुमागमः अनेन सूत्रेण स्यात्। यतोहि सूत्रं कथयति सर्वनस्थानाभ्यवहित पूर्वत्व विशिष्टस्य अधातोः उगितस्य उगितः अत्र नुमागमः भवति। अत्र नुमागमः कथं स्यात्? किन्तु आवश्यकता वर्तते। चेत् नुमागमः न भविष्यति तर्हि गोमान् यवमान् इत्यादि प्रयोगाः न सिद्ध्यन्ति।
तो इष्यते च तस्यात् तर्हि कथं भवेत्? यतो हि यावत् किमपि सूत्रादिकं नास्ति, वचनं नास्ति, तद् न भवितुमर्हति। तच्च अन्तरेण यत्नं न सिद्ध्यति। अतः प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रम् आवश्यकं वर्तते। एवं भूतानां प्रयोगाणां सिद्धये एतत् सूत्रम् आवश्यकम्। एवं रीत्या एतस्य सूत्रस्य प्रयोजनं दृढ़तया भगवता भाष्यकारेण प्रतिपादितम्। तत् पुनः प्रश्नः भवति, अस्ति प्रयोजनम् एतत्, अर्थात् एतस्य यत् प्रयोजनं सूत्रस्य तदत्तं वर्तते, तस्य केनापि अन्येन तत्र प्रकारेण सिद्धान्तेन वा समाधानं भवितुमर्हति न वा, अथवा अनेनैव एतत् समाधानं भवितुमर्हति। भाष्यकारः कथयति अस्ति प्रयोजनम्, अर्थात् किं तर्हि, अर्थात् एतस्य प्रयोजनमस्ति। एतत् सूत्रं विना तत्तत् यानि यत् यत् प्रयोगा विशेषाः सन्ति तेषां समाधानं न कथमपि भवितुमर्हति इति कृत्वा एतत् सूत्रम् आवश्यकमेव। किं तर्हि इत्यनेन प्रतिपादितम्। उद्योतकारः अतएव किं तर्हि इत्यस्य विषये वदति, मम तु निर्दोषमेव तव कश्चित् दोष प्रतिभासोऽस्ति चेत् वद। एवं रूपेण प्रश्नगर्भेण अत्र उत्तरं वर्तते। अर्थात् मम भाष्यकार्य दृष्टा एतस्य सूत्रस्य यत् प्रयोजनं दत्तं वर्तते तत् प्रयोजनं समीचीनमस्ति। तस्य प्रयोजनस्य सिद्धये एतत् सूत्रम् आवश्यकं वर्तते। फलतः एतस्य विषये अन्यस्य कस्यचित् आक्षेपस्य अभावात् एतत् सूत्रम् आवश्यकमेव स्वीक्रियते च। अन्यत् प्रयोजनं तत्र दीयते, लुकि उपसंख्यानम्। लुकि उपसंख्यानं कर्तव्यम्, अर्थात् यत् अत्र सूत्रं यत् दत्तं वर्तते तत्र केचन दोषाः अपि आपतन्ति। तो प्रयोजनानां सिद्धिः दोषाणां शमनं यदा भवति तदेव स सिद्धान्तः सिद्धान्तः भवति। अत्र केचन दोषाः दीयन्ते। लुकि उपसंख्यानं कर्तव्यं 5-7। किं पुनः कारणेन सिद्ध्यति? लोपे ही विधानं, लोपे ही प्रत्ययलक्षणं विद्यते, तेन लुकि न प्राप्नोति, लुक्युपसंख्यानं करणीयम्। अत्र प्रश्नः भवति, प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं वर्तते। प्रत्ययलोपेऽपि तन्निमित्तकं कार्यं स्यात् इति सूत्रार्थः वर्तते। तो यत्र लोपपदेन लोपः नास्ति अपितु लुक्पदेन लोपः वर्तते, तत्र कथं स्यात्? यथा पञ्चशब्दः सप्तशब्दः, अत्र पञ्चन शब्दः सप्तन शब्दः वर्तते। नान्तौ एतौ द्वौ शब्दौ। एतेभ्यः अत्र जस् विभक्तिर्भवति अथवा शस् विभक्तिर्भवति। एतेषां श्रान्ता षट् इति षट् संज्ञा भवति। षट् विहोलिः तेन ससुरलुप् भवति, तेन पंच सप्त भवति। तो तस्मिन् समये पंचन इति सप्तन इत्यवस्थायाम् अत्र पद संज्ञा करणीया। यदा पद संज्ञा न स्यात् तर्हि न लोपः प्रातिपदिकान्तस्य सूत्र नकारस्य लोपः न स्यात्। पद संज्ञा विधानाय तज्जशोः आवश्यकता वर्तते। प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन जस् प्रत्ययमादाय शस् प्रत्ययमादाय अत्र पदत्वं स्वीकृत्य न लोपः प्रातिपदिकस्य नकारस्य लोपः भवति। किन्तु यदा अतो हि अत्र लुक् शब्देन लोपः, तर्हि प्रत्ययलक्षणस्य तत् प्रत्ययलोप प्रत्ययलक्षण सूत्रस्य प्रवृत्तिरेव न स्यात्। तर्हि यदा जशसोर अभावात् अत्र पदसंज्ञै न स्यात्। पदसंज्ञाभावात् अत्र न लोपः प्रातिपदिकस्य सूत्रस्य नकारस्य लोपः न स्यात्। तेन पंचन सप्तन इति प्रयोगः स्यात्, पंचसप्त इति प्रयोगः न स्यात् इति तात्पर्यं वर्तते। लोपे हि प्रत्ययलक्षणं विधीयते, तेन लुकि न प्राप्नोति। तदा उच्यते न वा अदर्शनस्य लोपसंज्ञत्वात्, अर्थात् न वा कर्तव्यम्। अर्थात् लुकि
एतस्य उपसंख्यानकरणस्य आवश्यकता नास्ति। कथं नास्ति? किं कारण? अदर्शनस्य लोपसंज्ञत्वात्। अर्थात् यत्र यत्र अदर्शनं तस्य तस्य लोपसंज्ञा भवति। अदर्शनं लोपसंज्ञी वर्तते। अदर्शनं लोपसंज्ञं भवति इत्युच्यते। लुमत संज्ञाश्चापि अदर्शनस्य क्रियन्ते। अर्थात् लुक् संज्ञा, श्लू संज्ञा, लुप संज्ञा एताः अपि सर्वाः संज्ञाः अदर्शनस्यैव भवन्ति। तो अत्र यत्र कुत्रापि प्रत्ययस्य अदर्शनं वर्तते, लोप शब्देन वा भवतु लुमता शब्देन वा भवतु, तत्र सर्वत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रस्य प्राप्तिर्भवति इति समाधानम् अत्र दत्तं वर्तते। तेन अत्र षड्भ्यो लुक् इति सूत्रेण जश्शसोर् लुक् सत्यपि एतस्य सूत्रस्य तत्र प्रत्ययलोप प्रत्ययस्य प्रवृत्तिर्भवेत्। तेन तत्र लोपे सति तत्र जश्शसोर् प्रत्ययत्वं प्रत्ययौ आदाय जश्शसौ प्रत्ययौ आदाय प्रत्ययलोपे प्रत्ययलक्षण इत्यनेन अत्र पदसंज्ञायां सत्यां न लोपः इति सूत्रेण नकारस्य लोपे कृते पंच सत्ते अन इति एवं भूतानां प्रयोगाणां सिद्धिरत्र जायते। अत्र भाष्यकारः पुनः विचारयति यद्येवं प्रत्ययादर्शनं तु लुमत् संज्ञम्। भवान् यथा कथयति यत् अदर्शनं लोक संज्ञं भवति, लुमत् संज्ञश्चापि अदर्शनस्य क्रियन्ते, तेन लुक्यपि भविष्यति। अर्थात् लुक् सत्यपि प्रत्ययलोप प्रत्ययलक्षणम् इत्यस्य प्रवृत्तिः भवितुमर्हति। किन्तु कश्चन दोषः अत्र आपतति। कस्य दोषः? प्रत्ययादर्शनं तु लुमत् संज्ञम्। अर्थात् प्रत्ययादर्शनं यद् यद् भवति तत्सर्वं लुमत् संज्ञम् अपि प्राप्नोति। अर्थात् लुमत् संज्ञम् अपि प्राप्नोति, लुमत् संज्ञम् अपि भवति। तत्र प्रश्नः भवतु नाम लुमत् संज्ञा लसंज्ञम् कः दोषः? तत्र को दोषः? उच्यते तत्र लुकि श्लू विधि प्रतिषेधः। अर्थात तत्र एवं क्रियते तत्र लुकि श्लू विधि प्रतिषेधः करणीयः, तत्र श्लू विधि न भवेत्। तत्र लुकि श्लू विधि प्राप्नोति स प्रतिषेध्यः। का लुक विधि भवति, श्लू विधि भवति? कस्य दोषः तत्र स्यात्? अस्ति हन्ति श्लौ इति निर्वचनं प्राप्नोति। यदा अत्र अस् धातु वर्तते हन धातु, तस्मात् तत्र ति प्रत्ययः, अत्र शप इत्यस्य तत्र शप प्रत्ययः विधीयते। शपः आदिप्रत्ययः शप इति लुक् भवति। तस्य लुक् यः लुक् वर्तते तस्य श्लू अपि संज्ञा स्यात्। तेन श्लौ इति द्वित्वं स्यात्। तेन अस्ति इत्यत्र हन्ति इत्यत्र दोषः, अस्ति इत्यत्र आस्ति इति रूपं स्यात्, हन्ति इत्यत्र जहन्ति इति रूपं स्यात्। अयं दोषः आपतति। फलतः तस्य प्रतिषेधः करणीयः। भाष्यकारः कथयति अयं दोषः न भवितुमर्हति, न वा पृथक् संज्ञाकरणात्। अत्रात् यः दोषः भवद्भिः दत्तः सः दोषः अत्र न भवति। किं कारणं? पृथक् संज्ञाकरणात्। अर्थात यत्र लुक शब्देन अदर्शनं भवति तस्य लुक संज्ञा भवति, यत् श्लू इति शब्देन अदर्शनं भवति तस्य श्लू संज्ञा भवति, यत्र च लुप पदेन अदर्शनं भवति प्रत्ययस्य तस्य लुप संज्ञा भवति। तो येन शब्देन अदर्शनं क्रियते तस्य सैव संज्ञा भवति, तेन अन्यस्य कृतम् अन्यस्य न प्राप्नोति। न वा एष दोषः। किं कारणं? पृथक् संज्ञाकरणात्, पृथक् संज्ञाकरण सामर्थ्यात् लुक् श्लू विधिर्न भविष्यति इति भाष्यकारः समाहितवान्। अग्रे तत्र विचारो भवति। तस्मात् अदर्शन सामान्यात् लोभ संज्ञा लुमत संज्ञा अवगाहते। अत्र भवति तस्मात् अदर्शन सामान्यात्, अर्थात् अदर्शन सामान्यस्य तत्र लोप संज्ञा भवति, लुमत संज्ञा अपि भवति। सर्व तत्र लोप संज्ञा लुमत संज्ञा अवगाहते। अत्र पुनः तत्र विचारः भवति
यद्ये यथैव तर्हि अदर्शन सामान्यात् लोप संज्ञा लुमत संज्ञा अवगाहते एवं लुमत संज्ञा अपि लोप संज्ञाम अवगाहिरन्। अर्थात यथा अदर्शन सामान्य से लोप संज्ञा लुमत संज्ञा अवगाहते एवं लुमत संज्ञा या वर्तते सा अपि लोप संज्ञाम अवगाहिरन्। तत्र प्रश्नः भवति तत्र को दोषः स्यात् भवतु नाम तथा उच्यते अगोमती गोमती संपन्ना इति गोमती भूता। अत्र गोमती भूता इत्यत्र यतो हि ची इत्यस्य लोपः वर्तते इति कृत्वा लुक् तद्धित लुकि इति सूत्रेण अत्र ङीपः लोप लुक् स्यात्। तेन गोमत् भूता इति स्यात् गोमती भूता इति रूपं न स्यात्। अत्र अयं दोषः आगच्छति। तस्य दोषस्य समाधानं कथं भवति? भाष्यकारः कथयति ननु चात्रापि नवा पृथक्करणात् इत्येव सिद्धम्। अर्थात अत्र नवा पृथक्करणात् यत् तत्र तर्कः दत्तः वर्तते यतो हि पृथक् संज्ञाकरणं वर्तते। अत्र ची प्रत्ययस्य यः लोपः वर्तते तस्य लुक् विषये तत्र कार्यं न भवितुमर्हति यतो हि पृथक् संज्ञाकरणं वर्तते। तत्समाधानं तु कर्तुं शक्यते। तस्मिन् विषये विचारः भवति यथैव तर्हि पृथक् संज्ञाकरण सामर्थ्यात् लुमत् संज्ञा लोप संज्ञा नावगाहन्ते एवं लोप संज्ञापि लुम संज्ञा नावगाहेत। तात्पर्यं किम् आगच्छति? पृथक् संज्ञाकरणात् यथा लुमत् संज्ञा लोप संज्ञा नावगाहन्ते तथैव लोप संज्ञा अपि लुम संज्ञा नावगाहेत। अर्थात तत्र प्रवेशस्य न भवति। तत्र स एव दोषः। अतएव लुक्युपसंख्यानम् तत्र लुक्युपसंख्यानं कथं स्यात् कथम् अत्र तस्य समाधानं भवितुमर्हति? तत्र पंच सप्त एतेषां प्रयोगाणां सिद्धि कथं भवितुमर्हति? सः दोषः आगच्छत्येव पुनः। तदा उच्यते अस्ति अन्यत् लोप संज्ञायाः पृथक्करणे प्रयोजनम्। अत्र लोप संज्ञायाः पृथक् संज्ञाकरणे प्रयोजनं वर्तते। किम्? लुमत संज्ञास यदुच्यते तत् लोप मात्रे मा भूत। लुमत संज्ञास तत्र लुमत संज्ञास अर्थात लुक् स्लु लुप् इति शब्देन यत् प्रत्ययस्य लोपः वर्तते तन्निमित्तकं यत् कार्यं तद् लोप मात्रे न भवति इत्यर्थः। अर्थात लुक् तद्धित लुक् इति प्रवृत्ति गोमती भूता इत्यत्र न भवति। लुमति प्रतिषेधात्म अत्र समाधानान्तरं वार्तिकं वर्तते। अथवा यदयं न लुमताङ्गसिति प्रत्ययलक्षणं प्रतिषेधं सास्ति तद् ज्ञापयति आचार्यः भवति लुकि प्रत्ययलक्षणम्। अत्र तात्पर्यं किं वर्तते? अग्रे सूत्रं वर्तते न लुमताङ्गस्य। न लुमताङ्गस्य सूत्रं लुमता शब्देन तन्निमित्तम् अङ्गकार्यं न स्यात् इति कथयति। तन्निमित्तकम् अंगकार्यं न भवति अन्यत् कार्यं भवति। अनेन ज्ञायते यत् तत्र लुकि प्रत्ययलक्षणं भवति। अनेन तत्र फलतः अत्र लुकि सत्यपि यतो हि पंचन सप्तन इत्यत्र अंगकार्यं नास्ति नकारस्य लोपस्य कृते। पदसंज्ञापि अंगकार्यं नास्ति। अतएव तत्र अर्थः वर्तते लुप्ताङ्गस्य लुमता शब्देन लुप्ते तन्निमित्तकम् अंग कार्यं न स्यात्। तो अंग कार्यस्य निषेधः वर्तते। अंगोद्देशकं यत् कार्यं तन्न भवति किन्तु अन्यत् यत् कार्यं तद् भवितुमर्हति। फलतः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य प्रवृत्तेः सत्त्वात् अत्र नकार तत्र पदसंज्ञा स्यात्। पदसंज्ञायां जातायां तत्र लोपः अपि स्यात् तर्हि तत्र दोषः न भवति। एवं सम्यक् समाधानं भगवता भाष्यकारेण अत्र विहितम्। अत्र अग्रेपि कश्चन विचारः वर्तते यतो हि स विचारः गरीयान् वर्तते। समय तत्र अधिकं समयम् अपेक्षते इति कृत्वा अत्रैव विरम्यते। श्वः पुनः एतस्मिन् विषये अग्रे वयं विचारं करिष्यामः। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।